सर्वेभ्यः सर्वाभ्यश्च नमो नमः। श्रीललितात्रिपुरसुन्दर्याः दिव्यसहस्रनामस्तोत्रं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। स्वर्गापवर्गदा शुद्धा जपापुष्पनिभाकृतिः ओजोवतीद्युतिधरा यज्ञरूपा प्रियव्रता या देवी स्वर्गं मोक्षं च ददाति सा स्वर्गापवर्गदा या अविद्याजनिता मालिन्यरहिता अतः शुद्धा जपाकुसुम इव यस्याः वर्णः सा जपापुष्पनिभाकृतिः सा ओजोवती च सा कान्तियुक्ता अर्थात् द्युतिधरा सा यज्ञरूपा च सा व्रतप्रिया च अतः प्रियव्रता अर्थात् देवं देवीं च उद्दिश्य यत् करोति व्रतं नरः तत्सर्वं शिवयोस्तुष्ट्यै जगज्जननशीलयोः न भेदस्तत्र मन्तव्यः शिवशक्तिमयं जगत् इति भविष्योत्तरपुराणे कथितं तां देवीं परामम्बिकां ध्यायेत्। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया या सा कष्टसाध्या अतः दुराराध्या यस्याः सङ्कल्पम् अवरोद्धुं न शक्यते अतः सा दुराधर्षा सा पाटलीकुसुमप्रिया अर्थात् यस्य शुक्ल एवं रक्तवर्णस्य पुष्पं पाटला इति रोचते यथा पद्मपुराणे कथितं श्रीवृक्षे शङ्करो देवः पाटलायां तु पार्वती इति सा या सा महत्परिमाणयुक्ता अतः महती सा मेरुपर्वते वसति अतः मेरुनिलया अपि च सुरतरुः मन्दारः यस्याः प्रिया तां मन्दारकुसुमप्रियां देवीं परामम्बिकां ध्यायेत् इति।